जगत दुर्गाय विश्वा ओश्च पृथ्वे बहुलान उर्वे भवातोकाय तनयाय गण्योः मग्ने प्रतपाहसि देवः मध्येष्वा मञ्जन्येष्वेभ्यः यद्गोमयम् प्रमिनाम प्रदानि विदुषान् देवा विदुष्टराजः विश्ववावृणादि विद्वान् ये भद्देवागुम् मृदुभिः कल्पयाति महित्वम् वेदम् घृतस्य गुह्यानि नामा समे सप्तरत्ना तथा ना प्रतिवान् जित्वा घृतमाचरण्येत् अग्ना विष्णो महिधाम प्रियम् वाम् वेथो घृतस्य गुह्याजुषाणा समे समे सुष्टुतेर्वा वृथाना प्रतिवान् जित्वा घृतमुच्चरण्येत् आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम् हवन् देवी दुजुषाणा घृता चेषक्मान्नो वाचमुषतेषु नोदो बृहस्पते दुषस्वनो हव्यानि विश्वदेव्यास्वरत्नानि दाशुषे पित्रे विश्वदेवाय पृष्टे यज्ञैर्विधे मनवसा हविर्भिः बृहस्पते सुप्रजा वीरवन्तो वयङ्कस्यामपदयोरधीना बृहस्पते अनियधर्यो अर्हाद्युमद्विभाजि क्रतुमज्जनेषु यद्वेदयच्छवसर्थ प्रजा तत तस्मासु त्रिविणन्धेः चित्रम् आनो मित्रा वरुणा घृतैर्गव्योतिमुक्षतम् मद्धारजागुंसि सुक्रतो प्रभाहवाजतिदञ्जीवसेन आनो गव्योतिमुक्षतम् घृतेन आनो जनेश्वमयदयुवानाश्रुतम् मे मित्रा वरुणाहमेव अग्निम् वक्पोर्व्यङ्गिरा देवपीडे वसूना पर्यन्तपुरप्रियम् मित्रम् न क्षेत्रसाधसम् वक्षो देववतो रथः शूरो वा भृत्सुनासुजते देवानाय्यन्मनो यजमानयक्ष